अभिद्योते
भग सुदानु सो भग सुदानुर्यति सो दानु यस्वान निप्रीषति स्वे आयुषि आयुषि दुरोणे ओणे विश्वा दुरोण इति दुहो ओणे श्वेत इदस्मै सुदिना सुदिना सा सुदिना शासते दृष्टिः दृष्टिरितिष्टिः अन्तामिते ते सुमते सुमतिमिति सो मते घोषर्वाक्षते भावता भावता जनता जनामि यं यङ्गेः कीर्तिगेः अश्वास्त्वाश्वान् इति सो अश्वा सुरथा सुरथा मर्जयेम रथास्मे क्षत्राणि अस्मे इत्यस्मे क्षत्राणि धारये धारये रणोद्योन योनि विद्योन यत्वा भूरी भूर्या आचरेत् उपात्मन् दोषावस्थः दोषावस्तर्दीति वागुंसम् दोषावस्तरिति दोषावस्तः दीति वागुंसमनो द्योन योनि विद्योन दस्वा सुमनसः सुमनस इति सो मनसः अभिद्युम्नास्थिवागुंसः अस्थिवागुंसो जनानामिति जनाना स्वश्वः स्वश्वस्सु हिरण्यः इति सो अश्वः सुहिरण्यो अग्ने इति सो हिरण्यः अग्न उपयाति याति वसुमता उपयातीत्युप याति वसुमता रथेन वसुमते दिवसुमता रथेनेति रथेन तस्य त्राता भवसि भवसि तस्य सखायः ते आदिक्षमानुषगे आनुषच्युजोषते जोषदिति जुजोषते महो रुजामि बन्धुता बन्धुता वचोभिः वचोभिस्तत् वचोभिरिति वचः भिः पितुः गोतमात् गोतमादनो यायेति याय नः अस्य वचसः वचसश्चिकिद्भिः होतः होतर्यविष्ठ शुक्रतो शुक्रतो दमूणाः क्रतो इति सो क्रतो दमूणा इति दमूणाः स्वप्रजस्तरणयः अस्वप्नज इत्यस्वप्नजः सुषेवा सुषेवा अतन्द्रासः इति सो सेवाः अतन्द्रासो मृगाः अश्रमिष्ठाः अश्रमिष्ठा इत्यश्रमिष्ठाः पायवः पायवः सद्भ्रियञ्चः निषद्य निषद्याग्ने सद्येति नि सद्य अग्ने तव पान्तो वमूरेत्यमूरा पायवः पायवो माम देय मतेयन्ते ते अग्ने पश्यन्तः पश्यन्तो अन्धं दुरितात् दुरितादरक्षन् अरक्षन्नित्य
रक्षन् सुकृतः विश्ववेदाः सुकृत इति सुकृतः वेदादिप्सन्तः विश्ववेदा इति विश्ववेदाः सन्त इति त्रिभवः स धन्यः धन्य इति स धन्यः प्रणीतेत्यश्याम प्रणीतीति प्रणीतिश्याम वाजान् वाजानिति वाजान् शंसासूदय सत्यताते नुष्ठुया इति सत्यताते अनुष्ठुया कृणुहि अह्रयाणेत्यह्रयाणाते ते अग्ने समिधा विधेम इति संविधा विधेम प्रति स्तोमम् स्तोमगं शस्यमानं गृभायेति गृभाय अशसो रक्षसः रक्षसः पाहि पाह्यस्मान् द्रुहः द्रुहो निदः मित्रमहो अवद्यात् मित्रमः इति मित्रमहः अवद्यादित्यवद्यात् रोहणं वाजिनम् रक्षोहनमिति रक्षः हनम् वाजिनमा आजिघर्मे मित्रम् मित्रम् प्रतिष्ठमुप उपयामि शर्मा शर्मेति शर्मा नो अग्निः अग्निः क्रतुभिः समिद्धः क्रतुभिरिति क्रतुभिः समिद्धः सः समिद्ध इति सिद्धः दिवासः हरिषः पादो पातु नक्तम् नक्तमिति नक्तम् विश्योदिशा बृहदा भाति अत्यग्निः अग्निराविः विश्वानि विश्वानि कृणुते महित्वा महित्वेति महित्वा देवी देवीर्मायाः सह दे दुरेवाः शिषिते दुरेवा इति दुः एवाः शीते शृङ्गे शृङ्गे रक्षसे शृङ्गे रक्षसे विनिक्षे शैति विनिक्षे उत स्वानासः नासो दिविषन्तो अग्ने स्तिग्मायुधाः युधा रक्षसे स्तिग्मायुधा इति दिग्मा आयुधाः रक्षसे हन्त वै हन्त वा ओ मित्यो अपेक्षिते अस्य प्र रुजन्ति रुजन्ति भामाः नवरन्ते परिबाधो अदेवीः बाध इति परि बाधः अदेवीरित्यदेवीः वासविदुः प्रसवे प्रसवेश्विनोः प्रसवे अश्विनोर्बाहुभ्याभ्याम् पूष्णः बाहुभ्यामिति बाहुभ्या उष्णो हस्ताभ्या हस्ताभ्यामा ददे ददेभिः फिर
रसे अहि नारिहि नारि रसे अहि परिलिखिता परिलिखिता गुम रक्षः परिलिखितमिति परिलिखितम् रक्षः परिलिखिता परिलिखिता अरातयः परिलिखिता इति परिलिखिताः अरातय इदमः अहगुम रक्षसः सो ग्रीवाः ग्रीवा अपि कृन्तामि कृन्तामि यः अस्मान् अस्मान् द्वेष्टि यं च वयं द्विष्मः इदमस्य ग्रीवाः ग्रीवा अपि कृन्तामि कृन्तामि दिवे अन्तरिक्षाय अन्तरिक्षाय त्वा पृथिव्यै त्वा शुन्धता लोकः लोकः पितृशदनः सदनो यवः पितृशदन इति पिते सदनः अहि यवय अस्मद् अस्मद्वेषः अस्युते दिवम् दिवग्निस्तभान आन्तरिक्षान्तरिक्षम् प्रण पृथिवी इन्द्रकुम्भ कुम्भत्युतानः मारुतः मारुतो विनोतु विनोतु मित्रा वरुणयोः मित्रा वरुणयोः धर्मणा धर्मणा ब्रह्मवणिम् ब्रह्मवणिम् ब्रह्मवणिरिति ब्रह्मवणिम् क्षत्रवणिम् क्षत्रवणिगुं सुप्रजावणिम् क्षत्रवणिमिति क्षत्रवणिम् सुप्रजावणिगुं रायस्पोषवणिम् सुप्रजावणिमिति सुप्रजावणिम् रायस्पोषवणिं परि स्पोषवणिमिति रायस्पोषवणिम् पर्योहामि योहामि ब्रह्म ब्रह्मदृगुंह क्षत्र क्षत्रन्द्रगुंह प्रजा प्रजान्द्रगुंह प्रजागुंह कायः स्पोषम् पोषन्द्रगुंह भगतेन कृतेन द्या वा पृथिवी वा पृथिवी आ द्या वा पृथिवी इति द्या वा पृथिवी प्रणेथा प्रणेथा इन्द्रस्य सदः सदोऽपि विश्वजनस्य छाया जनस्येदि विश्वजनस्य छाया परि त्वार्वणः इमाः भवन्तो भवन्तु विश्वतः श्रुतो वृद्धायुम् वृद्धायुमनो वृद्धायुमिति वृद्धा आयुम् अनुवृद्धयः भयो जुष्टाः जुष्टा भवन्तु जुष्टयः जुष्टय इन्द्रस्य स्योः स्योरसि इन्द्रस्य इन्द्रस्य ध्रुव मसि अर्यैन्द्र इन्द्रमसि असीन्द्राय त्वा वेदि त्वा मनोबलगहनः रक्षो हन इति रक्षः हनः हनो वैष्णवान् बलगहन इति बलगहनः इष्टवान् खनामि खनामीद अहन्त बलगम् बलगमुत् उत्पपामि यन्नः समानः समानो यमसमानः समानो निचखान निचखानेति निचखान रमेण करोमि करोमि यः न समानः यः यो समानः समानो
गायति अरादीयति गायत्रेण गायत्रेण छन्दसा छन्दसा बबाढः बाढो मलगः अबबाढ इत्यव बाढः मलगः किम् मलग इति मलगः अत्र अत्र भद्र भद्रं तद् कर्णौ सह सह विराट विराट सपत्र सम्राट सपत्र सम्राटसी सम्राट भ्राकृम्य स्वराट भ्राकृम्य हे भ्राकृम्य हाणसी स्वराटि स्व अभिमातिहा विश्वराड्भिमाति विश्वराडसी वाराडिति विश्वराड् विश्वासाष्ट्राणाष्ट्राणागुं हन्ता रक्षोहनः रक्षोहनो बलगहनः रोहन इति रक्षः रोक्षामि वैष्णवान् वैष्णवान् रक्षोहनः रोहनो बलगहनः रक्षोहन इति रक्षः हनः गहनो बलगहन इति बलगहनः नयामि नयामि वैष्णवान् द्वेषो यवयाराति रक्षोहनः रोहनो बलगहनः रक्षोहन इति रक्षः हनः गहनो बलगहन इति बलगहनः वस्त्रणामि शृणामि वैष्णवान् वैष्णवान् रक्षोहनः रक्षोहनो बलगहनः इति रक्षः हनः बलगहनोऽभि हन इति बलगहनः अभिजुहोमि वैष्णवान् वैष्णवान् रक्षोहनौ सोहनौ बलगहनौ रक्षोहनाभिति रक्षः हनौ बलगहनावुप बलगहनाभिति बलग हनौ बलधामि धामि वैष्णवी रक्षोहनौ वैष्णवी इति वैष्णवी सोहनौ बलगहनौ रक्षोहनाभिति रक्षः हनौ बलगहनौ परि बलगहनाभिति बलग हनौ हरियोहामि ऊहामि वैष्णवी वैष्णवी रक्षोहनौ वैष्णवी इति वैष्णवी सोहनौ बलगहनौ रक्षोहनाभिति रक्षः हनौ गहनौ परि बलगहनाभिति बलग हनौ स्तृणामि स्तृणामि वैष्णवी रक्षोहनौ वैष्णवी इति वैष्णवी सोहनौ बलगहनौ रक्षोहनाभिति रक्षः हनौ गहनौ वैष्णवी बलगहनाभिति बलग हनौ वैष्णवी बृहन् वैष्णवी इति वैष्णवी बृहन्नसि अहि बृहद्ग्रावा बृहति बृहद्ग्रावेति बृहत् ग्रावा बृहतीमिन्द्राय इन्द्राय वाचम् वाचम् वद वदेति वद विभोरसि विभोरिति वि प्रवाहणः प्रवाहणो वह्निः वाहन इति प्रवाहनः वह्निरसि हव्यवाहनः हव्यवाहन श्वात्रः वाहन इति हव्य वाहनः श्वात्रोऽसि प्रचेता तथा
Ma,
भदे भदे तद् एकत्वं सोम सोम देवः देवो देवान् देवानुपागाः इदमः अहं मनुष्यः व्रतपते व्रतानां व्रतपतिः व्रतपतिरसि व्रतपतिरिति व्रतपतिः या मम तनोः तनोस्त्वयि अभूत् अभूरियं यगुंसा सामये या तव तनु अभूत् अभूयेषा त्वयि यथा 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 यथन्नौ यथमिति यथा यथा नौ व्रतपते व्रतपते व्रतिनो व्रतपत इति व्रतपते व्रतिनो व्रतानि व्रतानि इति व्रतानि यज्ञायै देवः यज्ञाय इति देव यज्ञायै देवत्वा सविता सविता मध्वा ध्वानक्तो नक्तोषधे औषधे त्रायस्व त्रायस्वै नग्स्वधिते स्वधिते मा इति स्वधिते वैनम् येन गुंहि गुंसी गुंसेर्दिवम् दिवमग्रेण अग्रेण मालेखी लेखीरन्तरिक्ष अन्तरिक्षम् मध्येन मध्येण शतवर्षः विलोह लोह सहस्रवर्षाः सहस्रवर्षावि सहस्रवर्षा इति सहस्रवर्षाः विभयं भयगुं रुहेम रुहेमयं यन्त्वा अयज्ञस्वधितिः प्रणिनाय प्रणिनाय महते नायेति प्रणिनाय महते सौभगाय सौभगाय छिन्नः अच्छिन्नो रायः राय सुवीरः सुवीर इति सुवीरः पितृषदनः सदनो यवः पितृषदन इति पितृ स
सगणः भोसि अतिजभय भयास्मत् अस्मद्वेषः शो यमय यमयारते अरादे पितृणागं सगण नमसि अतिस्वावेशः स्वावेश इति सु आवेशः अग्रेगाणि नेत्रणाग्रे गाणां वनस्पतिः वनस्पतिरधि अधिक्वा स्थास्यति स्थास्यति तस्य तस्य वित्तात् देवः देवस्त्वा सविता मध्वा सुपिप्पलाभ्यः सुपिप्पलाभ्यः पलाभ्य इति सो पिप्पलाभ्यः औषधेभ्यः औषधेभ्य उत औषधेभ्य इत्योषधेभ्यः दिवम् निमज्ञस्तभानान्तरिक्षम् प्रणा पृथिवी उपरेण उपरेण दृगुम्ह हते धामानि धामान्युष्मसि युष्मसि मध्ये मध्ये गावः वो यत्र यत्र भूरिशृङ्गाः भूरिशृङ्गा अयासः भूरिशृङ्गा इति भूरि शृङ्गाः अयास इत्ययासः अत्राः तत् दुर्गायस्य विष्णोः दुर्गायस्येत्युरुगायस्य विष्णोः परमं पदम अदभागे भूरे भूरेरिति भूरे कर्माणि कर्माणि पश्यत यतः यतो व्रतानि तानि पस्पशे पस्पश इति पस्पशे इन्द्रस्य युज्यः युज्यः सखा खेति सखा तद्विष्णो परमा परमं पद सदा सदा पश्यन्ति पश्यन्ति सूरयः सूरय इति सूरयः चक्षुः सुरातता आततमित्या ततम् ब्रह्मवनिन्द्वा ब्रह्मवनिमिति ब्रह्मवनिम् वा क्षत्रवनिम् क्षत्रवणिगुं सुप्रजावणिम् क्षत्रवणिमिति क्षत्रवणिम् सुप्रजावणिगुं रायस्पोषवणिम् सुप्रजावणिमिति सुप्रजावणिम् रायस्पोषवणिम् परे स्पोषवणिमिति रायस्पोषवणिम् पर्युहामि ऊहामि ब्रह्म ब्रह्म दृगुम्ह क्षत्र क्षत्रम् दृगुम्ह प्रजा प्रजान् दृगुम्ह प्रजामिति प्रजा ब्रह्मरायः स्पोषम् पोषम् दृगुम्ह परिवेः परिवेरसि हरिवेति परि मनुष्याः अन्तरिक्षस्य अन्तरिक्षस्य त्वासानो सानाव गुहामि गुहामीति गुहामि त्वा भवेः भवेरसि भवेरित्युप वेस्युपो देवान् देवान् दैवेः
ऋषिजः बृहस्पति पदे धारया वसूने सोनि हव्या हव्याजे स्वदन्तान् देवत्वष्टः अष्टर्वसु हुरन्वरेवतेः रमध्वमग्नेः चरित्रमसि वृषणौ स्थः उर्वश्यसि स्यायुः आयुरसि पुरोरवा कृतेन नाक्ते अन्ते वृषण इत्यक्ते वृषणं दधाथा छन्दः दोनो अनुप्रायस्व जायस्वत्रैष्टुभं जागतं छन्दः दोनो अनुप्रायस्व जायस्व भवता तन्नः नस्स मनसौ मनसौ समोकसौ समनभाविति स मनसौ ओकसौ पसावित्यरेपसौ यज्ञगुं हिगुं सृष्टं हिगुं सृष्टं मा यज्ञपतिं जातवेदसौ यज्ञपतिमिति यज्ञपतिं जातवेदसौ शिवौ वेदसाविति जात वेदसौ शिवौ भवत मध्य अद्यनः दिनः आग्रामग्निः निश्चरति चरति प्रविष्टः ऋषीणा प्रविष्ट इति प्रविष्टः ऋषीणां पुत्रः पुत्रो अधिराजः अधिराज एषः अधिराज इत्यधि राजः देवहविः पाशेन हविरिति देव हविः पाशेन रथे धर्ष मानुषान् मानुषानभ्यः स्वाहा अभ्य इत्येभ्यः औषधेभ्यः औषधेभ्यः औषधेभ्य इत्योषधे पेरुः अधि स्वात्तञ्चित् सदेव सदेवमिति स देवम् हव्यमापः आपो देवेः स्वदतेन सन्ते प्राणः प्राणो वायुना अङ्गानि यज्ञपतिः यज्ञपतिराशिषापतिरिति यज्ञपतिः आशिषा घृतेन घृतेनात्ते अन्तौ पशुं पशुन्द्रायेथा गुं रेवतीः रेवतीः
यज्ञपते यज्ञपतिं प्रियधा यज्ञपतिमिति यज्ञपतिं प्रियधा विशत प्रियभेति प्रियधा विशत निधये निधये